अथ पुरुषोक्तम् ओं सहस्रशीर्षा ओं सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपातः स भूमिगं सर्वतः स्पृत्वात्यत्तिष्ठद्दशाङ्गुलम् पुरुष एवेदगं सर्वं यदभूतं यच्च भाव्यम् उतामृतत्वस्येषानो यदन्नेनातिरोहति एतावानस्य महिमातो ज्ञायांश्च पुरुषः पादोश विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽध्वम् उदयत पुरुषः पादोऽस्येहाभवत्पुनः ततो विश्वं व्यक्रामत् शासनानसने अभि ततो विराड जायद् विराजो अधिपुरुषः स जातो अत्यरिच्यत् पश्चात् भूमिं मथो पुरः तस्माद् यज्ञात् सर्वहुतः संभृतं पृखदाज्यम् पशुंस्ताश्चक्रे वायव्यान्नारण्या ग्रामाश्च ये तस्माद्यज्ञात् सर्वहुतः तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जगिरे छन्दागंसी जगिरे तस्माद्यजुस्तस्मादजायत तस्मादस्वाजायन्त एके चोभयोदतः गावो ह जगिरे तस्माद्जाता जायवयः तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋखयश्च ये यत्पुरुखं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किं मुरुपादा उच्येते ब्राह्मणोश्च मुखमासीद् बाहुराजन्यः कृतः उरु तदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोताद्वायुश्च प्राणाश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगं शेषो द्यौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोतात् तथा लोकाकल्पयन् यत्पुरुषेण हविखा देवायज्ञम तन्वत वसन्तोऽस्यासीदाजं ग्रीष्मा इधमः शरद्धभिः सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः सकृताः सप्तास्यासन् परिधयस्त्रीः सप्तसमिधः कृताः तेन यज्ञं सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः देवा यद्यज्ञं तन्वाना अवधनन् पुरुषं पशुम् यज्ञेन यज्ञम् अयजन्त देवास्तान् धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः इत्थं पुरुषोक्तं पुरुषाय विष्णुरूपाय अर्पणमस्तु।